ध्याये नित्यं गणेशं परमगुणयुतं ज्ञानसंस्थं त्रिनेत्रम् एकं देवम् अनेकं परमरुचितं देवदेव प्रसन्नं तुण्डात्तण्डाढ्यागण्डोद्गलितमदजालोलमत्ताळजालं श्रीमन्तं विघ्नराजं साकालसुखकरं श्रीगणेशं नमामि। मूलमन्त्राधिष्ठानदेवताभ्यो नमः। जय मे ध्यानं समर्पयामि। ओम त्रिं ह्रीं क्लीं ग्रौं गं गणपतये वरवरदा सर्वजनं मे वसमानय स्वाहा। श्रीलक्ष्मी गणपतिदेवताभ्यो नमः। जय मे ध्यानं समर्पयामि। आवाह्यमे आवाहनं समर्पयामि। आवाह्यमे आवाहनं समर्पयामि। ओम ऐं क्लीं क्लीं असाकालह्रीं सौः सकलाह्रीं त्रीं ध्याये नित्यं गणेशं परमगुणयुतं ध्यानसंस्थं त्रिनेत्रम् एकं देवम् अनेकं परमरुचितं देवदेव प्रसन्नं तुण्डात्तण्डाढ्यागण्डोद्गलित मदजालोलमत्ताळजालं श्रीमन्तं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि। श्री शक्ति गणपति देवताभ्यो नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा। ओम तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्राधिष्ठानदेवताभ्यो नमः। श्री गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। ओम भूर्भुवः स्वाहा। तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्राधिष्ठानदेवताभ्यो नमः। आवाहयामि आवाहनं समर्पयामि। नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि। ओम भूर्भुवः स्वाहा। आम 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 तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्राधिष्ठानदेवताभ्यो नमः। पिता माता स्वरूपा गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा। आम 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 भूर्भुवः तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्राधिष्ठानदेवताभ्यो नमः। पिता माता स्वरूपं गायत्री देवी नमः। आवाहयामि आवाहनं समर्पयामि। नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि। ओम भूर्भुवः स्वाहा। ओम भूर्भुवः स्वाहा। ज्ञं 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 तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्राधिष्ठानदेवताभ्यो नमः। पंचमुख दशभुज गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा। ज्ञं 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 तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्राधिष्ठानस्वरूप श्री पंचमुख दशभुज गायत्री देवी नमः। आवाहयामि आवाहनं समर्पयामि। नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि। ओम भूर्भुवः स्वाहा। ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ब्रह्माणि स्वरूप गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा। ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ओम ब्रह्माणि स्वरूप तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्रस्वरूप ब्रह्माणि स्वरूप गायत्री देवी नमः। आवाहयामि आवाहनं समर्पयामि। नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि। ओम भूर्भुवः स्वाहा। ईं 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 तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। परम पोषक शक्ति स्वरूपिणी गायत्री वैष्णवी स्वरूप गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा। ईं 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 ओम तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्रस्वरूप परम पोषक शक्ति स्वरूपिणी वैष्णवी गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा। ओम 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 तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। ओम मूलमन्त्रस्वरूपिणी शाम्भवी दिव्य शक्ति स्वरूपिणी शाम्भवी दिव्य शक्ति स्वरूप गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा। ओम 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 तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। शाम्भवी दिव्य शक्ति स्वरूपिणी शाम्भवी गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि। ओम भूर्भुवः स्वाहा। अम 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 तत्सवितुर्वरेण्यं देवस्य धियो यो नः प्रचोदयात्। मूलमन्त्राधिष्ठानस्वरूप उद्धारक शक्ति स्वरूपिणी गायत्री देवी नमः। जय मे ध्यानं समर्पयामि। आवाहयामि आवाहनं समर्पयामि। ओम भूर्भुवः स्वाहा।
अम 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् उद्धारक शक्ति स्वरूपिणे उद्धारक शक्ति स्वरूपः गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः गुम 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप सद्गुरुस्वरूप गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः ओम गुम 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् सद्गुरुस्वरूप गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै नवरत्न खचित सिंहासनार्थं पुष्प अक्षतां समर्पयामि ओम भूर्भुवः स्वः ओम भूर्भुवः स्वः खम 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप सर्व पाप विनाशकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः खम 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 ओम तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप सर्व पाप विनाशनकर गायत्री देवी नमः आवाहयामि आवाहनं तस्मै नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि ओम भूर्भुवः स्वः ओम भूर्भुवः स्वः अरुम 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 ओम तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप सद्गुण वरदान प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै ओम भूर्भुवः स्वः ओम अरुम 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप सद्गुण वरदान प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं समर्पयामि ओम भूर्भुवः स्वः औं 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी उन्नत मार्ग प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः औं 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणे उन्नत मार्ग प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः ओम मम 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप सर्वबन्ध विमुक्ति प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः मम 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी सर्वबन्ध विमुक्ति प्राप्तिकर गायत्री देवी नमः आवाहयामि आवाहनं तस्मै नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि ओम भूर्भुवः स्वः ओम शं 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 ओम तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् पूर्वजन प्रारब्ध प्राप्ति विमोचनकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः शं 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप पूर्वजन प्रारब्ध प्राप्ति विमोचनकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः शं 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूप बुद्धि सिद्धि प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः शं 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी बुद्धि सिद्धि प्राप्तिकर गायत्री देवी नमः आवाहयामि आवाहनं तस्मै नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि ओम भूर्भुवः स्वः ठं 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी कष्ट विमुक्ति प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः ठं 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 तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी कष्ट विमुक्ति प्राप्तिकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वः ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं तत्सवितुर्वरेण्यं भर्गोदेवस्य धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी सुबुद्धि प्राप्ति प्रदायिनी
सरस्वती स्वरूपा गायत्री देवी नमः आवाहयामि आवाहनं तत्मे ध्यायामि ध्यानं तत्मे आवाहयामि आवाहनं तत्मे ओम भूर्भुवः स्वाहा ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं ऐं ह्रीं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्राधिष्ठानस्वरूपिणे ओम शुद्धि सुद्बुद्धि सद्बुद्धि प्रदायिनी सरस्वती स्वरूपा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै नवरत्न नवरत्न सिंहासनं समर्पयामि ओम भूर्भुवः स्वाहा लं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्राधिष्ठानदेवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं समर्पयामि ऐश्वर्यवृद्धिकरा महालक्ष्मी स्वरूपिणी गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वाहा लं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी ऐश्वर्यवृद्धिकरा महालक्ष्मी स्वरूपिणी गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं समर्पयामि ओम भूर्भुवः स्वाहा क्षं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी शत्रुसंहारकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं समर्पयामि ओम भूर्भुवः स्वाहा क्षं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी शत्रुसंहारकर गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि ओम भूर्भुवः स्वाहा ऐं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम मूलमन्त्रस्वरूपा अदृश्य सहकार गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै केचरी गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वाहा ऐं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणी अदृश्य केचरी गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि ओम भूर्भुवः स्वाहा अलूम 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपा संतुष्ट दाम्पत्य जीवन प्राप्तिकरा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वाहा अलूम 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् संतुष्ट दाम्पत्य जीवन प्राप्तिकरा गायत्री देवी नमः आवाहयामि आवाहनं तस्मै नवरत्न खचित सिंहासनार्थं पुष्पाक्षतां समर्पयामि ओम भूर्भुवः स्वाहा क्लीं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपा संतान सौभाग्य प्राप्तिकरा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं समर्पयामि ओम भूर्भुवः स्वाहा क्लीं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपा संतान सौभाग्य प्राप्तिकरा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं समर्पयामि ओम भूर्भुवः स्वाहा हम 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्राधिष्ठानस्वरूपिणे सुख शांति प्राप्तिकरा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वाहा हम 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणे सुख शांति प्राप्तिकरा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वाहा श्रीं क्लीं श्रीं क्लीं श्रीं क्लीं श्रीं क्लीं श्रीं क्लीं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणे पुत्रिका प्राप्तिकरा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं तस्मै ओम भूर्भुवः स्वाहा श्रीं क्लीं श्रीं क्लीं श्रीं क्लीं श्रीं क्लीं श्रीं क्लीं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्रस्वरूपिणे पुत्रिका प्राप्तिकरा गायत्री देवी नमः ध्यायामि ध्यानं तस्मै आवाहयामि आवाहनं समर्पयामि ओम भूर्भुवः स्वाहा शं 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूलमन्त्राधिष्ठानदेवी स्वरूपिणी
जीवन मुक्ति प्राप्त करा गायत्री देवी नमः जय मे जानतु मे अवाहि मे अवानुतु मे ओम भूर्भुवः स्वाहा ओम क्ले ओम भूर्भुवः स्वाहा ओम शम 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 तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् बलवन्त्रादिष्टानस्वरूपिणे जीवन मुक्ति प्राप्त करा जीवन मुक्ति प्राप्त करा गायत्री देवी नमः जय मे जानतु मे अवाहि मे अवाहं समर्पयामि ओम ह्रीं मित्ररवे सूर्यभवन गंगो निरंजयगर्भा मरीचि आदित्य सवितृर्क भास्करेभ्यो नमः बलवन्त्रादिष्टान देवताभ्यो नमः श्री छाया उषादेवी सिरुदा प्रत्यक्ष सूर्य नारायण मूर्ति देवताभ्यो नमः जय मे जानतु मे अवाहि मे अवाहं मे ओम ह्रीं मित्र रवि सूर्य भानु खग पूषा हिरण्यगर्भ मरीचि आदित्य सवितृर्क भास्करेभ्यो नमः बलवन्त्रादिष्टान देवी नमः देवताभ्यो नमः श्री छाया उषादेवी सिरुदा प्रत्यक्ष सूर्य नारायण मूर्ति देवताभ्यो नमः जय मे जानतु मे अवाहि मे अवाहं मे ओम नमो भगव ओम ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः मूलमन्त्राधिष्ठान देवताभ्यो नमः जय मे जानतु मे अवाहि मे अवानुतु मे ओम भूर्भुवः स्वाहा ओम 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 ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः मूलमन्त्राधिष्ठान देवताभ्यो नमः श्री लक्ष्मी नारायण स्वामी नमः जय मे जानतु मे अवाहि मे अवानुतु मे ओम ऐं ऐं क्लीं असा करणीं सौः सकला ह्रीं श्रीं ओम ओम हर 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 नमः शंभवे नमः योभवे नमः योभवे नमः शंकराय महेश्वराय च नमः शिवाय शिवतराय च मूलमन्त्राधिष्ठान देवताभ्यो नमः श्री राजराजेश्वरी वासुमति कामेश्वर स्वामी नमः जय मे जानतु मे अवाहि मे अवानुतु मे ओम ऐं कैयैल ह्रीं क्लीं असा कहलारीं सौः सकला ह्रीं श्रीं ओम नमः शंभवे नमः योभवे नमः शंकराय महेश्वराय नमः शिवाय च शिवतराय च मूलमन्त्राधिष्ठान देवता स्वरूपिणे श्री राजराजेश्वरी वासुमिता कामेश्वर स्वामी नमः जय मे जानतु मे अवाहि मे अवानुतु मे नवरत्न गजदिंहासनार्थं पुष्पार्चनां मे पादयोः भाज्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि ओम अभिवस्त्रासु वसना ओम अभिवस्त्रासु वसनांजलि ढापतिनो दिखा परिवाराव चंद्रा भट्टवेनो हिरण्यहस्तानो रुद्रेदु सुमा वस्त्रे मंत्रप्रभे उपैतमां देवस कीर्ति चमन्ना सहापराद्र भूतो परास्ते कीर्ति मुतदात भे उपैतम तुर्भे अलंकरणार्थम अक्षदां तुर्भे पुष्पै पूजयामि अलंकरणार्थम अक्षदां तुर्भे पुष्पै पूजयामि ओम ऐं ऐं क्लीं असा ओम ऐं ह्रीं क्लीं भूर्भुवः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणेश्वरो गणाध्यक्षो गणराज्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणमूर्ति गणपति गणत्राता गणञ्जयः गणनाथो गणक्रीडो गणदेवो गणाधिपः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराट् गणराट् गणगोप्ताङ्गो गणाङ्गो गणदैवतम् ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणवन्त गणस्तोत्र गणप्रदः गणप्रियसखः सस्वत् गणप्रियसु सुहृद सदा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणप्रियऋतो नित्यं गणप्रीतिवर्धनः गणमण्डलमध्यस्थो गणकेलीपरायणः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणाग्रणे गणेशानो गणगीतो गणोज्यः गण्यो गणितो गणसेनो गणोदतः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणवीतिप्रमुखो गणवीत्यापारकः गणनाथो गणप्रौढो गणकर्ता गणप्रभुः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं असा करणीं सौः सकला ह्रीं श्रीं गणसेनो गणतिरो गणप्राज्ञो गणैकराट् गणाग्रजो गणनामाजा गणपावनपुत्रः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं असा करणीं सौः
सकलानिं श्रीं गणजित गणगर्भस्थो गणप्रणमानसः गणगरो परिहर्ता गणो गण नमस्कृतः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गणाच्युताङ्घ्रिगुलो गणरक्षण कुरुतो सदा गणजाता गणगुरुगुण प्रणीतोग्रह ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गणागणभरत्रता गणाधेरणोद्रः गणसेतु गणनुतु गणकेतु गणाग्रहः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गणहेतु गणग्राही गणानुग्रहकारकः गणागणभूर्गणागणवरप्रदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गणस्तुतो गणप्राणो गणसर्वस्वदायिकः गणवल्लभमूर्तिश्च गणभूतिगणेस्तुतः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गणसौख्यप्रदाता जागरणदुःखप्रणाशनः गणप्रदीतनामाजा गणाभीष्टकरसुतस्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गणमान्यो गणख्यातो गणविदो गणोत्कणः गणपालो गणवरगणगौरवदायिकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गणगज्जन संतुष्टो गणसत्यन्दकसुतः गणराजो गणस्त्रीजो गणाभयङ्करक्षणात्वा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गणमुक्ताभिषिक्तश्च गणसैन्यपरस्परः गुणातीतो गुणमयो गुणत्रय विभागः पुरुत्वा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गुणे गुणाकृतिधर गुणधारी गुणप्रियः गुणपूर्णो गुणाम्बुदो गुणभो गुणदुर्गः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गुणागुणशरीरं गुणमन्वितः गुणस्रष्टा गुणेश्वरो गुणेश्वरो गुणेश्वरः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गुणस्रष्टा जगत्संगो गुणसंगो गुणैकरान् गुणप्रविष्टो गुणभो गुणैकृतजराचरः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गुणप्रणसन्तुष्टो गुणेन वराङ्कः गुणैकपूर्गणश्रेष्ठो गुणज्येष्ठो गुणप्रभुः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं बुद्ध्यो गुणसम्बुद्धो गुणकेरं सदा गुणप्रणयवान् गुणप्रकृति गुणवाजनं वा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गुणप्रणतमाताभ्यो गुणकेतो गुणोत्पुरः गुणवान् गुणसम्पन्नो गुणान्नन्दितमानसः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गुणसञ्चार चित्रो गुणसञ्चयसुन्दरः गुणगौरव गुणाधारो गुणसमृद्धेतरः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गुणकृतगुणज्ञं गुणाग्रज गुणपारदृक् गुणप्रजारी गुणैः गुणागुणवेद कृत्वा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गुणाकरो गुणकर गुणप्रवर्धनः गुणघोडचिरो गौणसर्वसंसारधिष्ठितः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकला ह्रीं श्रीं गुणदक्षिणसमार्जो गुणलक्षणतत्त्ववित्तो गुणहारी गुणगणो गुणसङ्गसकसदा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं असकरणीं सौः सकलरीं श्रीं गुणसंस्कृतसंसार गुणतत्त्ववेदिकः गुणगर्भधरो गौणसकृतगतयो गुणः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि
मुदियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं मत्सकरणीं सौः सकलारीं त्रीं गुणादित्यो गुणले गुणविस्मृतः गुणगौरव दाता जागुणदाता गुणप्रदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्समुद्रवडे इन्द्रमद्भूदेवच्यदेमहे धियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं मत्सकरणीं सौः सकलारीं त्रीं गुणगुणसम्बन्धो गुणात् गुणवान् धर्मं गुणहृत्यो गुणस्थायी गुणदायी गुणोत्करः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्समुद्रवडे इन्द्रमद्भूदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं मत्सकरणीं सौः सकलनीं त्रीं गुणचक्रधरो गरुणावतारो गुणबान्धवः गुणबन्धु गुणप्राज्ञो गुणालयः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं मत्सकरणीं सौः सकलानीं त्रीं गुणदाता गुणप्राणो गुणगोपो गुणाश्रयः गुणयाये गुणदायी गुणपो गुणपालकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं मत्सकरणीं सौः सकलानीं त्रीं गुणावृततनं गौणो गीर्वाणो गुणगौरवः गुणोत्पूजितो गुणोत्प्रीतिदायकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं मत्सकरणीं सौः सकलानीं त्रीं गुणवत्कीर्तिश्चा गुणवत्तरसमृद्धः गुणवत्परतो नित्यं गुणवत्प्रीतिपालकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकलानीं सौः सकलाघ्नीं त्रीं गुणवत्गुणसन्तुष्टो गुणवत्रजतस्वः गुणवत्तरक्षणपरो गुणवत्प्रणयप्रियः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलाघ्नीं त्रीं गुणवच्चक्रसञ्चारो गुणवत्कीर्तिवर्धनः गुणवत्गणचित्तस्थो गुणवत्गुणरक्षकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गुणवत्पोषणकरो गुणवत्सिद्धिसूत्रः गुणवत्सिद्धिदाता जागुणवत्गौरवप्रदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलाघ्रीं त्रीं गुणवत्प्रवणस्पान्तो गुणवत्गुणभूषणः गुणवत्कल्पद्वेषीगणः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गुणस्तुतो गुणवत्यापरयामधुनस्पृहः रजो गणपतिगचितविशारदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गजाक्षोगजकर्णोदो गजराजो गजाननः गजरोपतरो गजितोद्धरध्वनिः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गजाधीशो गजाधारो गजासुरजोद्धरः गजदन्तो गजवरो गजकुम्भो गजध्वनिः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गजमाजो गजमजो गजश्री गजगर्जितः गजामजहरो नित्यं गजपुष्टप्रदायकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गजोत्पदी गजत्रदा गजहेतु गजादिभः गजमुख्यो गजगुणप्रभरो गजदैत्यः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलाघ्रीं त्रीं गजकेतु गजाध्यक्षो गजसेतु गजाकृतिः गजवंशो गजप्राणो गजसेव्यो गजप्रभुः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गजमुत्तो गजेसारो गजेशो गजमुखः गजदन्तधरो गजान्मद्भो गजवेत्रमूर्तो ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे धियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गजच्छन्नो गजाग्रस्तो गजाजी गजाजियः गजराट् गजगदस्तो गजगञ्जकवञ्चकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गजचितोजितदैत्यासुरगजत्रादुष्णवः गानाभ्यो गानकुशलो गानतत्त्ववेचकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गोदेवच्यदेमहे दियो योनः प्रचोदयात् ओम ऐं ऐ इलरीं क्लीं असकरणीं सौः सकलानीं त्रीं गानस्त्रागी गानरसो गानज्ञानपरायणः गानागवाभ्यो गानाङ्गो गानप्रणचेतनः ओम ऐं ह्रीं क्लीं
भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां ह्रीं त्रीं गानपुत्गानचित्रो गानविद्यां शारदः गानध्ययो गानगम्यो गानध्यानपरायणः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानभूर्गानशैलस्या गानशालीगतश्रमः गानविज्ञानसम्पन्नो गानश्रवणलालसः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानयुक्तो गानमया गानप्रणयमाण सदा गानध्याता गानबुद्धि गानोत्तमः पुनः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानोत्सुको गानभूमि गानसिंहो गुणोत्तरः गानाङ्गज्ञानमानवान् गानमानवान् गानवेसलः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानवत्प्रणयो गानसमुद्रो गानभूषणः गानसिन्धु गानभरो गानप्राणो गानाश्रियः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानैकपूर्गानपुष्टो गानदिष्टो गानैकदृग्भो गानवत्तो गानरुचिः गानवत्प्रियः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानान्तरात्मा गानाढ्यो गानप्रासमसदा गानमाया गानधरो गानविद्यां शोधकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानाहिता गुणो गानेन्द्रो गानलीलोकप्रियः गानादिशो गानयो गानधारगतीस्फुरः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गानमन्मानदो गानभूति गानैकभूतवान् गानदानततो गानदानदानविमोहितः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुधरश्रेणी गुरुतत्पार्थदर्शनः गुरुस्तुतो गुरुगुणो गुरुमाय गुरुप्रियः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुकीर्ति गुरुभुजो गुरुभट्टः गुरुप्रभो गुरुलक्षणसम्पन्नो गुरुद्रोह पराङ्मुखः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुकीर्ति गुरुभुजो गुरुभट्टः गुरुप्रभो गुरुलक्षणसम्पन्नो गुरुद्रोह पराङ्मुखः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां ह्रीं त्रीं गुरुविद्या गुरुप्राणो गुरुबाहुलोच्यः गुरुदैत्यप्राणहारो गुरुदैत्यापारकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुगर्भरो गुरुप्रवरो गुरुधर्मः गुरुगौरो दाता च गुरुभिक्त्यापारकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुसुन्दो गुरुस्कन्दो गुरुशङ्करप्रदः गुरुभावो गुरुगुणो गुरुश्री गुरुगुरुमुक्तो ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुरो गुरुवीरां सह गुरुप्रणयलालसः गुरुमुख्यो गुरुगुणस्थायी गुरुगुणसदा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुसंसेवेत्ता च गुरुमानप्रदायकः गुरुधर्मसमानज्यो गुरुधर्मनिकेतनः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुदैत्यो गुरुक्षेत्रो गुरुसैन्यो गुरुजितेः गुरुधर्माग्रहण्योदो गुरुधर्मधुरन्धरः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां ह्रीं त्रीं गरिष्ठो गुरुसन्तापशमनो गुरुपूजितः गुरुधर्माधरो गुरुधर्माधारो यदापः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं ऐलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुशास्त्रविचारो गुरुशास्त्रकृतोज्जमः
गुरु सहस्रार्थ गुरु सहस्राल यस्तदा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः उदयो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्र फलप्रदः गुरु श्री गमनो तामा प्रायश्चित निवारकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः यो नः प्रचोदयात् ओम ऐं ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरु संसार सुखदो गुरु संसार दुःखवतो गुरु श्रद्धा परो गुरुभानखण्डाम तम समृद्धो ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः यो नः प्रचोदयात् ओम ऐं ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरु प्रसन्नमूर्तिश्च गुरु शापविमोचकः गुरुकान्ति गुरुमयो गुरुशासनपालकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः उदयो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरुतन्त्रो गुरुप्राज्ञो गुरुभो गुरुदेवतं गुरुविक्रम संचारो गुरो गुरुविक्रमः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरुक्रमो गुरुप्रेष्ठो गुरुपाखण्डकण्डकः गुरुगज्जन संपन्नो ब्रह्मांडो गुरुगज्जतः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरुपुत्रबलिसुखो गुरुपुत्रभयापः गुरुपुत्रभरत्राता गुरुपुत्रवरप्रदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं ह्रीं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरुपुत्रार्थसमनो गुरुपुत्रार्थनाशनः गुरुपुत्र प्राणदाता गुरुभक्तिपरायणः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गुरुविज्ञान भोगौर्भान वरप्रदः गौरभान सुधो गौरभान त्रसा भारकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गौरभान प्रियो गौरभान गौरवर्धनः गौरभान परित्राता गौरभान सकर्षदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गौरभान प्रभो गौरभान विधिप्रणासनः गौरीरे समुत्पन्नो गौरी वरदेनन्द्रः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गौरी स्तनभयो गौरी वरोणं गौरीकृतो गौरो गौरगण गौरप्रकाशो गौरवीर्वः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गौरी स्तनधनो गौरी प्रियपुत्रो गदाधरः गौरी वरप्रदो गौरी प्रणयो गौरसचिवः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गौरी गणेशतरो गौरी प्रणो गौरभावसः गौरात्मा गौरकीर्तिश्च गौरभावो गरीस्तद्रुक्को ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गोधुभो गोधुमीनाथो गोधुमी प्रणवलवः गोधुमाभिस्पृतो गोधुमाभेदायिकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गोधुमप्रणय प्रभो गोधुमाश्रमयुक्तः गोधुमे तीर्थसञ्चारी गोधुमे तीर्थनायकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गोधुमात्मधुरो गोधुमाधिनाशनः गोपदे गोधुरो गोपो गोपालप्रियदर्शनः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गोपालो गणाधीशो गोकस्पर्णवर्तकः गोत्सहस्रो गोपरो गोपकपि सुखापः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गोवर्धनो गोपगोपो गोपो गोकुलवर्तनः गोचरो गोचराध्यक्षो गोचर प्रीतिवृद्धि कुरुद्धो ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं भूमि गोगश्रोत्रधा गोसन्ता ब्रह्मृतकः गोष्ठो गोष्ठा स्त्रियो गोष्ठपदे गोधर्मर्तनः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चिनिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणं सौः सकलरिं त्रिं गोष्ठप्रियो गोष्ठमयो गोष्ठामि निवर्तकः
गोलो गो गोल गो गोवृत्ता गोस्तापः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोदो गोदुत्गणप्रेष्ठो गोदग्धा गोमय प्रियः गोत्रं गोत्रपति गोत्रपतिभू गोत्रपयापः ओम ऐं ह्रीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोत्रपतिगरो गोत्रप्रियो गोत्रार्धनसः गोत्रधारवरो गोत्रप्रवरो गोत्रदैवतम् ओम ऐं ह्रीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोत्रविख्यातधर्मजः गोत्री गोत्रप्रपालकः गोत्रसेतु गोत्रकेतु गोत्रहेतु गतक्रमः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोत्रात्रणकरो गोत्रपति गोत्रे सुपूजितः गोत्रपि गोत्रभिदाता गोत्रपि द्वरदायिकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोत्रभिः पूजितपदो गोत्रभिः शत्रुसूत्रः गोत्रभिः प्रीतानित्यं गोत्रभिः गोत्रपालकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोत्रभिः गतिर्तो गोत्रभित्राजरक्षकः गोत्रभिः चेदाता जः गोत्रभिः प्रणेत् सदा ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोत्रभिः वेणुगेता गोत्रभिः आनन्ददायकः गोत्रभिः गोप्रवरो गोत्रभिः सैन्यनायकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गोत्राधिपप्रियो गोत्रपुत्रीपुत्रो गिरिप्रियः गिरन्दाङ्ग्यो गिरन्दादगिरन्दाविग्रहः ओम भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थादिग्रन्थसञ्चारो ग्रन्थश्रवणलोलभः ग्रन्थादिप्रियो ग्रन्थप्रियो ग्रन्थार्थतत्त्ववित्तो ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थसंशयञ्जरी ग्रन्थवक्ताग्रहाग्रणे ग्रन्थं गीतगणो ग्रन्थगीतो ग्रन्थादिपूजितः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थारम्भस्तुतो ग्रन्थग्राहे ग्रन्थार्थभारतको ग्रन्थकृद्ग्रन्थविज्ञानो ग्रन्थसन्दर्भस्वतः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थकृत्पूजितपदो ग्रन्थकरो ग्रन्थपारायणः ग्रन्थपारायणपरो ग्रन्थसन्देहपञ्चकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थकृत्वरधाता च ग्रन्थकृत्वन्दतः ग्रन्थानुरक्तो ग्रन्थाङ्गो ग्रन्थानुग्रहदायिकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थान्तरात्मा ग्रन्थार्थपण्डितो ग्रन्थसंहृतः ग्रन्थपारमो ग्रन्थगुणग्रन्थग्रहः स्वाहा ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थसेतो ग्रन्थहेतो ग्रन्थकेतु ग्रहः ग्रन्थमुच्चो ग्रन्थगेयो ग्रन्थग्रन्थलासः ओम ऐं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थभूमे ग्रहश्रेष्ठो ग्रहकेतु ग्रहश्रियः ग्रन्थकारो ग्रन्थकारमञ्जो ग्रन्थप्रसारकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं ग्रन्थप्रवृत्तो ग्रन्थाङ्गो ग्रन्थप्रवणवार्गः ग्रन्थप्रवणसर्वाङ्गो ग्रन्थप्रणीतत्रः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गीतं गीतगणो गीतकीर्ति गीतविशारदः गीतवत्प्रयासो गीतप्रणयो गीतसंसुरः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणीं सौः सकलरीं क्लीं गीतप्रसन्नो गीतात्मा गीतरुणो गीतस्पृहः
यथा श्रीयोगितमयोगित तत्त्वार्थत्वविदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गीतसंसेयञ्चित्तागितसङ्गीतसत्नः यथार्थज्ञो यथातत्त्वं यथातत्त्वं यथा श्रियः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गीता सार्वदिगीतकृत्येतुकिरणासनः गीता सिक्तो गीतऋणो गीता विगतसंसरः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गीते कृत्येतपुतीगतप्रतोगतारसः गीतवाच्यपुडो गीतप्रभो गीततत्त्वार्थवित्तो ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गीतो गीतभेगित्यो गीता प्रवणचन्द्रः गतभिद्वेषो गतसंसारबन्धनः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गतवायोगतत्रासोगतत्वोगतोत्तरः गतासुगतज्ञानोगतश्चयोगतः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गतार्थगतसङ्कल्पोगतस्थितिस्ततः गतहङ्कारसञ्चारोगतर्पोगतायुतः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गतविघ्नोगतवायोगतागतमार्गः गतयतोगतवायोगतदोषोगते परः ओम ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गतसर्वविकारोदगतरञ्जरः गतकमृतभूपृष्ठोगतरगतकमृषः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गतसेनयुगतमानगतस्रमः गतक्रोधोगतग्लानिगतम्लानोगतप्रमः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गतभावोगतभोगतत्वार्थसंशयः गयासुरशरच्छत्रा गयासुरवरप्रदः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गयावसो गयानाथो गयाववीनमस्कृतः गयातीर्थफलाच्चित्तो गया यात्रा फलप्रदः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गयावयो गयाक्षत्रं गयाक्षत्रनिवासकृतः गयावाप्युतो गायमधुवर्तनसत्करः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गायको गायकवरो गायकेस्तबलप्रदः गायकप्रणयोगाता गायिका वैदायिकः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलाह्रीं त्रीं गायकप्रणस्पर्शो गायकप्रथमस्तुतः गायको गीतसंप्रीतो गायकोत्कटविग्रहः स्वः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गाणकेयो गायकेशो गायिकान्तरञ्जरः गायकप्रीतसंस्कृतगायिका दीनविग्रहः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गयोगे गणोगे चरतोगे तत्त्वो गायकत्रासग्रन्थो ग्रन्थतत्त्ववेचकः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गायकत्रासग्रन्थो ग्रन्थतत्त्ववेचकः गाढानुरागः ओम गायकत्रासग्रन्थो ग्रन्थतत्त्ववेचकः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलाह्रीं त्रीं गाढानुराग गाढाङ्गो गाढङ्गाजलोन्मः गाढापगाढजलधी गाढप्रज्ञोगतामयः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गाढप्रत्यलसंयतो गाढानुग्रहतत्परः गाढसलट्स्थापिज्ञो गाननिर्वृत्तसदकः ओम ऐं क्लीं भूर्भुवः स्वः ओम तत्सवितुर्वरेण्यं देवच्चिरमिः
धियो यो नः प्रचोदयात् ॐ ऐं क्लीं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गंगाधरे स्मृतो गंगाधरभयापः गंगाधर गुरु गंगाधर जातनुत सदा ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गंगाधर स्तुतो गंगाधरज्योतिस्मयः गंगाधर प्रियो गंगाधरो गंगाम्बुसुन्दरः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गंगाजलस्वादचित्रो गङ्गाधर्यः गंगाजलप्रणयवान् गंगातीर्विहार कृतो ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गंगाप्रियो गंगाजलवाग्रहणप्रसदः गन्धमादनसमां सुगन्धमादनकेली कृतो ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गन्धानुलप्तसर्वाङ्गो गन्धर्वतमुदमृतः गन्धो गन्धर्वराजतो गन्धर्वप्रियकृतः सदा ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गन्धर्वविद्यातत्त्वज्ञो गन्धर्वप्रीतिवर्धनः गकार बीजनिलयो गकार गरुमतो ॐ गौं ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गन्धर्वगणसंसेव्यो गन्धर्वप्रदायकः गन्धर्वगन्धमातङ्गो गन्धर्वकृतैवतं वा ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गन्धर्वगणवसञ्चित्ता गन्धर्वतर्पः गन्धर्वप्रवणस्वान्तो गन्धर्व गणसंस्तुतः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गन्धर्वाराध्यतपादाभ्यो गन्धर्वविहारकः गन्धर्वाभयदसस्वत् गन्धर्वभृतबालकः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गन्धर्वगीर्जतो गन्धर्वप्रणयोत्सुकः गन्धर्वगानश्रवणप्रणयी गरुडञ्जनः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गन्धर्वत्राणसन्नद्धो गन्धर्वस्यवरक्षमः गन्धर्वस्यैवराराध्यो गानं गानमृत्सुधा ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गच्छोगच्छपदगच्छनायको गच्छगर्भः गच्छराजो गच्छसो गच्छराज नमस्कृतः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गच्छ प्रियो गच्छ गुरो गच्छ त्राणकृतोज्जमः गच्छ प्रभो गच्छरो गच्छ प्रियो कृतोज्जमः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गच्छगदगणगच्छ मर्यादाभृतबालकः गच्छ दाता गच्छ भर्ता गच्छ वञ्जो गुरोर्गुरुः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गुरुत्वदाभिष्टपरप्रदः गीर्वाणगतिजलदो गीर्वाणगणसेवितः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गीर्वाणप्रदाता गीर्वाणविराजस्मृतः गीर्वाणगणसंवेदो गीर्वाणराधशोधनः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गीर्वाणधाम गीर्वाणो गुप्तो गीर्वाणगर्भर्थो गीर्वाणाद्यरुणित्यं गीर्वाणप्रदायकः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गीर्वाणशरणं गीर्वाणाम गीर्वाणसुन्दरः गीर्वाणप्राणदोगन्ता गीर्वाणानीकरक्षकः ॐ ऐं क्लीं भोर्भुवः स्वाहा ॐ तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गुह्याप्रगोगन्धमत्तो गीर्वाणपुच्छतः गीर्वाणप्रीतोत्राता यदुपुत्र गतायुतः ॐ ऐं क्लीं भोर्भुवः स्वाहा तत्सवितुर्वरेण्यं देवश्चिदमेः धियो यो नः प्रचोदयात् ॐ ऐं क्लीं वत्सकरणीं सौः सकलनीं श्रीं गीर्वाणसेवितपदो गीर्वाणमृत्तोगणान् गीर्वाणगोत्रप्रवरो गीर्वाणफलदायकः
ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं क्लीं वत्साकरणं सौः सकलह्रीं क्लीं गीर्वाणं प्रियकृताजा गीर्वाणकं सारोत्तो गीर्वाणकं सम्मति गीर्वाणं यस्नापः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलाघ्रीं त्रीं गीर्वाणं प्रणयोगता ग्रहणं समानतः गीर्वाणं ब्रह्मसंहिता गीर्वाणं गुरुपूजितः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं ग्रहो ग्रहपतिग्रहो ग्रहपीडा प्रणासुरः ग्रहस्तुतो ग्रहाध्यक्षो ग्रहेशो ग्रहदैवतम् ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं क्लीं ग्रहवर्ता ग्रहेशानो ग्रहेश्वरः ग्रहारज्जाग्रहदत्ता ग्रहणुक्ता गृहोत्कटः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं ग्रहागणो ग्रन्थवणितः ग्रहवन्दितः कविस्पुरोगिरिभिः गर्विशो गिरिविगर्वः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गवां प्रियो गवान् नादो विभिसारो गवां पते गव्य प्रियो गवान् गुप्ता गवि सम्पत्ति साधकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गविरक्षणसम्बद्धो गवां यरक्षणात् गवीगर्भरा गोदा गोप्रदा गोजयप्रदा ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः यो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गजायुध भरो गण्डो गण्डो नमस्कृतः गण्डसहस्रतारामणिवत्तारमिडतः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गुणगुणप्रियो गण्डग्रन्थारो गुणासनः गुणकेशो गुणकेशसहायो गुणलड्डु भुक्तो ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गुणभोगुणभोगुञ्जो गुणकेशवरप्रदः गुणकेशाच्युतपदो गुणकेशसदा ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गदाधराच्युतपदो गदाधरवरप्रदः गदायुधो गदापाणि गदयुधविशारदः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गदागतदर्पघ्नो गदगर्वप्रणासुरः गडगस्तपरित्रादा गदनाम्बरगण्डकः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गुहो गुहाग्रजगुप्तो गुहासायि गुहासिंहः गुहो प्रीतिकरो गूढो गूढगुल्भो गुणैकदृक् ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गिरिसानो गीर्देवी गीतसद्गुणः गीर्देवी गीर्प्रियो विभूतात्मा गोष्प्रीङ्करः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गीर्भूमि गिरिसंज्ञातो गिरिः प्रसन्नो गिरीश्वरः गिरीशो गिरिसायि गिरिराज सुखापः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गिरिराजाच्युतपदो गिरिराज नमस्कृतः गिरिराज भुवंस्तो गिरिराजाभयप्रदः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गिरिराजेश्वरतो गिरिराजप्रपालकः गिरिराजसुधातुनो गिरिराजाजयप्रदः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गिरिविरजमनस्तायि गिरिविरजरसदा गर्गो गर्गप्रियो गर्गदेवो गर्गनमस्कृतः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गर्गविधरो गर्गवर्धो गर्गसंसुतः गर्गीर्प्रसन्नात्मा गर्गानन्दकरसदा ओम ऐं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवच्चरिमेः धियो यो नः प्रचोदयात् ओम ऐं क्लीं वत्साकरणं सौः सकलह्रीं त्रीं गर्गप्रियो गर्गमानप्रदो
गर्गार वंजकः गर्गवर्ग परित्राता गर्गसिद्धि प्रदायिकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गर्गग्लानिहरो गर्गप्रमोदर संगतः गर्गाचार्यो गर्गमणि गर्गसम्मानभाजनः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गम्भीरगणत प्राज्ञो गणतानुसारो गणको गणक श्राद्धो गणक प्रणयोत्सवः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गणक प्रणस्वान्तो गणतो गणतागमः गज्जं गज्ज भयो गज्ज वज्ज विचाविशारदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गललग्रमहानको गणतच्चकरणमुदः गलत्पुष्टदानतो गलत्पुष्टसुखप्रदः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गम्भीरनाभिगम्भीरसुरो गम्भीरलोचनः गम्भीरगुणसम्पन्नो गम्भीरगतिशोभनः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गर्भप्रदो गर्भरूपः गर्भावत्रमार्गः गर्गागमनसम्रांसो गर्भदो गर्भसो ग्रंथो ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गर्भत्राता गर्भगुप्ता गर्भस्थगरसदा गर्भाश्रयोर्मयोर्मामयुवारकः ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गर्भधरो सन्तोषदकः गर्भगौरव साधनं साधनं गर्भवृद्धो ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं गर्याकृतमर्थे गर्गसन्तानसमनो गुरुराज सुखप्रदः ओम ऐं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवच्यतेमहे धियो यो नः प्रचोदयात् ओम ऐं क्लीं मसा करणीं सौः सकलरीं श्रीं नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः नमो व्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः ओम ह्रीं मित्ररवे सूर्यभानुकगमूल हिरण्यगर्भमरीचे आदित्य सवितृवर्कभास्करेभ्यो नमः ओम ह्रीं मित्ररवे सूर्यभानुकगमूल हिरण्यगर्भमरीचे आदित्य सवितृ अर्कभास्करेभ्यो नमः ओम ह्रीं मित्ररवे सूर्यभानुकगमूल हिरण्यगर्भ